वहन्तु वो जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यनगरस्तम्भाः चत्वारो हरिबाहवः। अद्य अवसरो वर्तते लक्ष्यार्थव्यञ्जकत्वस्य। पूर्वं हि उक्तं यत् सर्वे अर्थाः प्रायेण व्यञ्जकाः भवन्ति। तत्र वाच्यस्य व्यञ्जकत्वम् उक्तं, तदनन्तरं लक्ष्यार्थस्य व्यञ्जकत्वम् उदाहृतं काव्यप्रकाशे। तत्र प्राकृतगाथा वर्तते, साहेन्ति सहि सुअं इत्यादि। अस्याः गाथायाः संस्कृतच्छाया वर्तते, साधयन्ति सखि सुभगं क्षणे क्षणे दूनासी मत्कृते सद्भाव स्नेह करणीय सदृशकं विरचितं त्वया। अत्र काचन नायिका स्वसखीं प्रति वदति। प्रसंगः वर्तते यत् दूती नायिकया स्वनायकसमीपं प्रेषिता नायकम् अनुनेतुं, किन्तु नायकेन एषा दूती एव भुक्ता। अतः स्वनायकभुक्तां दूतीं प्रति नायिका वदति, हे सखे, त्वं दूना असि, त्वं संतप्ता असि, पीडिता असि। कस्य कृते? तर्हि मत्कृते, मम कृते। यतः त्वं कीदृशी? तो सुभगं साधयन्ति। ममजः सुभगः वर्तते नायकः, तं नायकम् अनुकूलयन्ति, अनुनयन्ति। मम रुष्टः नायकः मयि यथा अनुकूलः भवेत्, तथा त्वया महान् प्रयासः कृतः। तत्र नायकस्य अनुनयने त्वं संतप्ता जाता, यतो हि तत्र प्रयत्नाधिक्यं जातम्। तो हे सखी, सुभगं मदीयं नायकं साधयन्ति अनुनयन्ति त्वं मम कृते दूना असि। दूङ् उपतापे धातुः वर्तते, त प्रत्ययान्तं पदम् एतत् वर्तते। तो दूना संतप्ता असि। त्वया यत् कर्तव्यं तत् कृतं, त्वया विरचितं, त्वया तत्कर्म कृतं। कीदृशं तत्कर्म कृतं? यत्कर्म सद्भावस्य स्नेहस्य च सदृशं भवति। एतादृशं कर्म त्वया कृतं। सद्भावस्य स्नेहस्य च कार्यं वर्तते मम हितकरणम्। अतः त्वया कृतः
नायकानुनयः यः वर्तते स सद्भावस्य स्नेहस्य च यत् करणीयं भवति कर्म भवति तत्सदृशः एव वर्तते अनुनयः। मयि तव सद्भावो वर्तते स्नेहोऽपि वर्तते अतः मदर्थं त्वं नायकम् अनुनयन्ति भृशं दूना संतप्ता जाता इति अस्याः गाथायाः अभिप्रायो वर्तते। अत्र तां दूतीं प्रति एतादृशं वाक्यं प्रयुक्तं या अपकारं कृतवती, अतः अत्र मुख्यार्थबाधः अत्र जायते। तेन सर्वेषां पदानां विपरीतलक्षणया अत्र अर्थः भवति। तत्र पदं वर्तते साधयन्ति अनुनयन्ति इति वाच्यार्थः अस्ति, किन्तु स बाधितः अतः यत्र प्रतिकूलयन्ति रमणेन त्वं मम नायकं प्रतिकूलं कृतवती, अतः रमणेन अत्र प्रतिकूलतारूपः अर्थः लक्षणया साधयन्ति इति पदेन उपस्थितः भवति। पुनश्च सखीपदस्य मित्ररूपः अर्थः बाधितः अतः विपरीतलक्षणया अमित्ररूपः शत्रुरूपः अर्थः प्रतीयते। शत्रुता याः यत् आचरणं भवति तादृशी त्वं शत्रुः असि इति। दूना संतप्ता इति पदस्य लक्ष्यार्थः भवति हृष्टा असि, त्वं दुःखिता असि, यतो हि मम नायकः त्वया रमितः। एवं सद्भाव शब्दः यः वर्तते तत्र सत्पदस्य विपरीतलक्षणया लक्ष्यार्थः असत् भवति। एवं सत्पदम् असति लाक्षणिकम्, अतः असद्भावः वर्तते। असद्भावस्य स्नेहपदम् अत्र वैरे लाक्षणिकं भवति, अतः असद्भावस्य वैरस्य च यत् सदृशं कार्यं भवति रमणं, तद् रमणरूपं कार्यं त्वया कृतम् इति अत्र लक्ष्यार्थः प्रतीयते। एवं एतेषु पदेषु साधयन्ति सखी दूना सदादिपदम्, एतानि पदानि लाक्षणिकानि भवन्ति। तदनन्तरं लक्ष्यार्थ विषयकः
शाब्दबोधः जायते। मम सुंदरम प्रियतमं रमणेन प्रतिकूलयन्ति क्षणे क्षणे स्वकृते त्वं हृष्टासि। मत इत्यस्य स्व अर्थः स्वार्थे त्वम् अत्र प्रवृत्तासि। एवं असद्भावस्य वैरस्य च यत् करणीयं कार्यं भवति तदेव कार्यम् उपकारस्तु न कृतः अपकारस्त्वया विहितः इति लक्ष्यार्थ विषयकः शाब्दबोधः अत्र जायते। अत्र लक्ष्यार्थस्य व्यंजकत्वं मूले उच्यते। अत्र मत्प्रियं रमयन्त्या त्वया शत्रुत्वम् आचरितम् इति लक्ष्यं वर्तते। अर्थात लक्ष्यार्थ विषयकः एष शाब्दबोधः अस्ति। अस्यां वृत्तौ अत्र मत्प्रियम् इति प्रयुक्तम्। अनेन पदेन गाथायां प्रयुक्तं सुहम् अर्थात सुभगम इति पदं वर्तते। तस्य अर्थः विवृतः। मत्प्रियः अर्थात सुभगः तं मत्प्रियं रमयन्त्या। अत्र रम धातोः प्रयोगः कृतः। अनेन साधयन्ति इत्यत्र साधिः यः वर्तते, साध धातुः यः अस्ति तस्य पर्यवसितः अर्थः बोधितः कि साधयन्ति अर्थात रमयन्ति। अतएव प्रतिकूलयन्ति। एवं सह धातोः अर्थः रमतिना रम धातुना यत्र विवृतः वर्तते। पुनश्च सखी पदार्थः यः लक्ष्यार्थः वर्तते स शत्रुत्वम् इत्यनेन शत्रुत्वपदेन विवृतम्। अत्र आचरितम् इति शत्रुत्वाचारः त्वया कृतः। आचार पदार्थः अत्र यः वर्तते स शत्रुत्वाचारः अस्ति। एवं शुभक पदार्थस्य विवृतिः मत्प्रियमिति पदेन, साधयन्ति इति पदस्य विवृतिः रमयन्त्या इति पदेन, सखी इति पदस्य विवरणं शत्रुत्वम् इति पदेन, सद्भावस्नेह सदृश करणीय सदृशकम् अत्र करणीय पदं यत् वर्तते तेन आचारः, करणीय पदस्य विवृति आचारः त्वया आचारः विवृतः। एवं लक्ष्यार्थ विषयकः अत्र शाब्दबोधः जातः कि मम प्रियं रमयन्ति त्वं शत्रोः आचरणं कृतवती।
तदेव मूले उक्तम मत्प्रियं रमयन्त्या त्वया शत्रुत्वम् आचरितम् इति लक्ष्यम्। लक्ष्यार्थः अस्ति। अत्र पुनः प्रश्नः भवति यत् लक्ष्यार्थः यः वर्तते स तु पदार्थः वर्तते, किन्तु लक्ष्य पदार्थान्वय रूपः यः अत्र वाक्यार्थः अस्ति स वाक्यार्थः एव अत्र व्यञ्जकः अस्ति। तर्हि वाक्यार्थस्य लक्ष्यत्वं कथं वक्तुं शक्यते इति विचारणीयं भवति। यतो हि पदार्थः लक्ष्यः। अस्याः शङ्कायाः समाधानं केचन कुर्वन्ति यत् भट्टमते सर्वः अपि वाक्यार्थः लक्ष्यः भवति। अतः वाक्यार्थस्य लक्ष्यता यत्र अस्ति अतः लक्ष्यस्य व्यञ्जकत्वम् इति कथनं न विरुध्यति। प्रभाकर मते यथा वाच्यस्य पदार्थस्य अन्वये शक्तिः स्वीक्रियते, अभिधा एव स्वीक्रियते, तथैव लक्ष्यार्थस्य अन्वये लक्षणा एव स्वीक्रियते। अतएव विवरणे प्रतिपादितं वर्तते वाक्यार्थो भट्टमते सर्वोपि लक्ष्यः। यह तात्पर्यार्थपदेन पूर्वं विवृतः और गुरोरपि शक्यान्वये शक्तिः इव लक्ष्यान्वये लक्षणाय एव। प्रभाकर मते एवं साधयन्ति इत्यादि पदेन लक्षणया रमणादिरूपः प्रतिकूलतादिरूपः अर्थः उपस्थितः भवति। एवं लक्षणा विषयः तत्र पदार्थः, तथैव लक्षणा विषयः एव अन्वितः लक्ष्यार्थः वर्तते। अर्थात लक्ष्यार्थान्वय रूपः यः वाक्यार्थः सोऽपि लक्ष्यः अस्ति। एवं भट्टमते तथा च गुरुमते वाक्यार्थस्य लक्ष्यत्वं भवति, किन्तु अन्येषां मते येषां मते वाक्यार्थः लक्ष्यः नास्ति, वाक्यार्थे लक्षणा नास्ति, लक्षणायाः विषयता केवले पदार्थे एव स्वीक्रियते, तेषां मते वाक्यार्थे लक्ष्यत्वम् आरोपितं ज्ञेयं भवति। पदार्थगतं लक्ष्यत्वं पदार्थान्वय रूपे वाक्यार्थे आरोपितं वर्तते। अतएव उक्तम अन्यमते लक्ष्यार्थान्वये लक्ष्यपदम् औपचारिकं वर्तते। एवं मत्प्रियं रमयन्त्या त्वया शत्रुत्वम् आचरितम् इति यः वाक्यार्थः स्ववाक्यार्थोऽपि लक्ष्यः। तत्र वाक्यार्थे लक्ष्यता, लक्षणा विषयता, गुरुमते भट्टमते च वास्तवी वर्तते।
अन्येषां मते तु तत्र आरोपिता अस्ति। अतः पदार्थगतं लक्ष्यत्वम् आदाय लक्ष्यार्थान्वयरूपे वाक्यार्थेऽपि लक्ष्य इति व्यवहारः संपद्यते। एवं वाक्यार्थस्य अत्र लक्ष्यता अस्ति। अतः अयं लक्ष्यार्थः जातः। मत्प्रियं रमयन्त्या त्वया शत्रुत्वम् आचरितम् इति। अनेन व्यङ्ग्यार्थः कः भवति? तर्हि मूले तत्र उच्यते यत् तेन च, अर्थात तेन इति लक्ष्येन, लक्ष्यार्थेन वाक्यार्थेन कामुक विषयं सापराधत्व प्रकाशनं व्यङ्ग्यम्। कामुकः यः वर्तते नायकः, स एव विषयः यस्य वर्तते, एतादृशं सापराधत्वस्य प्रकाशनं बोधनं व्यङ्ग्यं वर्तते। अत्र प्रकरणवैशिष्ट्यं तु अस्त्येव, बोधव्यवैशिष्ट्यं वर्तते। बोधनीया या वर्तते दूती, तस्याम् असतित्वं व्यभिचारिणीत्वं प्रमाणान्तरेण निर्णीतं वर्तते। अतः व्यङ्ग्यं भवति यत् त्वम् अपराधं कृतवती। कामुकः यः वर्तते, मम प्रियः सुभगः, तेन सह तव यत् रमणं वर्तते, इदं रमणम् अपराधः अस्ति, त्वं सापराधा असि इति दूत्याः सापराधत्वस्य प्रकाशनं बोधनम् अत्र व्यङ्ग्यं वर्तते। अर्थात सापराधत्वं व्यङ्ग्यम् अत्र अस्ति। व्यञ्जनया सापराधत्वं बुध्यते। व्यञ्जनाजन्यम् एतत् प्रकाशनं वर्तते। अतः व्यञ्जनाजन्य ज्ञान विषयत्वेन सापराधत्वरूपः अर्थः अत्र व्यङ्ग्यः अस्ति। एवं अन्यथापि अत्र व्याख्यानं भवति कि कामुकः अपराधं कृतवान्। तो कामुक विषयं सापराधत्वम् अत्र प्रकाश्यते कि दूती संभोगः एकः अपराधः वर्तते। स सापराधः अस्ति नायकः इति। नायकस्य अपराधः अत्र प्रकाश्यते इति अपि अभिप्रायः वर्णितः भवति। अतः नायकः अधमः वर्तते। इत्थम् अत्र मत्प्रियं रमयन्त्या त्वया शत्रुत्वम् आचरितम् इति लक्ष्यार्थः जातः। पूर्वं तु वाच्यार्थः जातः यत् मत्प्रियं साधयन्त्या त्वया मित्रत्वम् आचरितम्, अनुकूलयन्त्या त्वया मित्रत्वम् आचरितम् इति वाच्यार्थः आसीत्। तदनन्तरं लक्ष्यार्थः, और लक्ष्यार्थेन च दूत्याः अपराधः अथवा नायकस्य अपराधः व्यङ्ग्यः भवति कि त्वं सापराधासि, स
नायकः सापराधः अस्ति सः अधमः वर्तते। अनेन वस्तुरूपेण व्यङ्ग्यार्थेन नायिकायाः विप्रलम्भस्य उद्दीपनं भवति। अतः विप्रलम्भशृङ्गारः अन्ते तु प्रधानरूपेण चर्वणायाः विषयः भवति। इत्थं लक्ष्यार्थस्य व्यञ्जकता भवति इति प्रदर्शितम्। पुनः अग्रे यथाक्रमं व्यङ्ग्यार्थस्य व्यञ्जकत्वम् उदाह्रियते। व्यङ्ग्यस्य यथा उ निच्चल निप्पन्दा इत्यादि प्राकृतगाथा अस्ति। तत्र संस्कृतच्छाया एषा वर्तते। पश्य निश्चल निस्पन्दा विशिनी पत्रे राजते बलाका निर्मल मरकत भाजन परिस्थिता शंख शोक्तिरिव। अत्र काचन नायिका कंचन नायकं प्रति संकेतस्थानं व्यञ्जनया प्रतिपादयति। तत्र वाच्येन कश्चन व्यङ्ग्यार्थः प्रतीयते, तस्मादपि व्यङ्ग्यार्थः एवं च अन्ते इदं संकेतस्थानं वर्तते इति व्यङ्ग्यार्थः अत्र फलति। तत्र नायिका वदति पश्य नायकं। पश्य इति क्रियायाः कर्म अत्र वर्तते वाक्यार्थः। यथा पश्य मृगः धावति, अत्र मृगकर्तृकं धावनं वाक्यार्थः एव कर्म भवति। पश्योदग्रप्लुतत्वाद् दीयति बहुतरं स्तोकमुर्व्यां प्रयाति। अत्रापि एष मृगः प्रयाति इति वाक्यार्थं कर्म। तो पश्य त्वम् अवलोकय किं तर्हि उच्यते बलाका राजते शोभते। बलाका जा वर्तते विषकंठिका, सा बलाका राजते कुत्र? तो विशिनी पत्रे। विशिनी वर्तते कमलिनी, तस्याः पत्रे बलाका शोभते। एषा कीदृशी अस्ति? तर्हि उच्यते निश्चल निस्पन्दा। कि निश्चला चासौ निस्पन्दा, चलात् निष्क्रांता वर्तते। निश्चला अस्ति, चलनं भवति, परप्रेरणा प्रयुक्तं कर्म। परेण यदि कश्चित् प्रेरितः भवति गच्छ, तदा कश्चित् गच्छति। तो अन्येन प्रेरिता या क्रिया भवति सा भवति चलनम्। यत्र पूर्वदेशत्यागः उत्तरदेशसंयोगश्च भवति चलनं गमनं। तो ऐसा बलाका न चलति, देशान्तरं न प्राप्नोति, निश्चला वर्तते। एवं
निस्पन्दा अस्ति, स्पन्दात् निष्क्रान्ता वर्तते, स्पदी किंचित चलने, किंचित चलनम अर्थात चेष्टा वर्तते। अस्याम चेष्टायाम अथवा स्पंदे सति देशांतर संयोगः पूर्वदेश त्यागश्च न भवति। यथा व्यजनम उपरि एकत्रैव स्पंदते चलति, त एषा निश्चेष्टापि वर्तते बलाका। एवं निश्चला निस्पंदा च बलाका विष्णी पत्रे कमलिनी पत्रे राजते। अन्यत् व्याख्यानं भवति निश्चल इति नायकस्य संबोधनं वर्तते कि हे निश्चल, निस्पंदा बलाका विष्णी पत्रे राजते। यदि त्वं चलेः तदा अस्याः निस्पन्दता भग्ना स्यात्, चकिता एषा भीता भवेत् इत्यपि भाषितं भवति, ज्ञातं भवति। सा कीदृशी वर्तते बलाका तर्हि उच्यते शंखशुक्तिः इव। शंखशुक्तिः इत्यत्र व्याख्यानं भवति शंखाभिन्ना शुक्तिः, शंखरूपा शुक्तिः। शुक्तिपदेन स जन्तुः बोध्यते, स प्राणी बोध्यते, यस्य शरीरम अस्थना निह्नुतं भवति, आच्छादितं भवति। अतः शंखा भिन्ना या शुक्तिः वर्तते सेव अस्ति। कीदृशी शंखशुक्तिः? निर्मल मरकत भाजन परिस्थिता। निर्मलं यत् वर्तते मरकतस्य भाजनं पात्रं तत्र स्थिता शंखशुक्तिः। शंखशुक्तिः धवला भवति। यदि सा निर्मल मरकत भाजने स्थाप्यते तदा तस्याः शंखशुक्तेः भाजने प्रतिबिम्बम् अपि भवति। एतेन सा शंखशुक्तिः द्विधा प्रतीयते, एका प्रतिबिंबभूता एवं च अपरा बिंबभूता। तत्र प्रतिबिंबभूतायाः शंखशुक्तेः बिंबभूतया शंखशुक्त्या यभेदः अस्ति इति मत्वा एकवचनं प्रयुक्तम्। तथैव विशिनीपत्रं यत् वर्तते तदपि अतीव निर्मलम् अस्ति। तत्र स्थिता या वर्तते बलाका तस्याः अपि प्रतिबिम्बं तत्र विशनीपत्रे भवति। अतएव टीकाकारा लिखन्ति बलाकायाः मिथुनत्वम् अत्र द्योत्यम्। कि बलाका द्वयं वर्तते, एका बलाका प्रतिबिंबरूपा अपरा च बिंबरूपा इति। एवं बलाका मैथुन्यस्य तत्र प्रतीति भवति। बिंब प्रतिबिंबयोः अभेदेन एकवचनेन निर्देशः कृतः इति वर्ण्यते। एवं अत्र विशनीपत्रे राजमानायाः बलाकायाः निश्चलत्वं निस्पन्दत्वं च वाच्यं वर्तते।
यतो हि निश्चलपदेन निस्पन्दपदेन च बोधितत्वं तत्र वर्तते। अतः वृत्तौ लिख्यते अत्र उ अनिच्चल निस्पन्दा इत्यादि गाथायां निस्पन्दत्वं यत् वर्तते वाच्यं तेन निस्पन्दत्वेन वाच्येन प्रतीयते बलाकायाम् आश्वस्तत्वं भयराहित्यं भयस्य अभावः प्रतीयते कि सा बलाका भीता नास्ति। अत्र वाच्यार्थेन निस्पन्दत्वेन बलाकायां भयस्य अभावः यः विद्यते यः प्रतीयते स व्यङ्ग्यार्थः वर्तते। यतो हि मुख्यार्थबाधः अत्र नास्ति, अतः लक्षणायाः अवसरः नास्ति। किंच निस्पन्दा इति पदस्य भयराहित्ये शक्तिरपि नास्ति, अभिधा अपि नास्ति। तब भयराहित्यं भयाभावः यत्र व्यङ्ग्यं भवति। यदि बलाकायां भयं भवेत् तदा तत्र चेष्टायाः अभावः न भवेत्, निस्पन्दता न भवेत्। भये सति चेष्टा भवति शरीरे। भयाभावस्य कार्यं वर्तते अत्र निस्पन्दत्वम् अथवा निश्चल इति बलाकायाः विशेषणत्वे निश्चलत्वम् इति। अतः व्यङ्ग्यं जातं कि बलाका आश्वस्ता वर्तते, बलाकायाम् आश्वस्तत्वं व्यङ्ग्यम् अस्ति भयराहित्यम्। भयाभावस्य कारणं वर्तते तत्र जनाभावः। यत्र बलाका अस्ति तत्र कश्चन यदि गच्छेत् तर्हि सा भीता भवेत्। एवं आश्वस्तत्वरूपेण व्यङ्ग्यार्थेन अत्र जनरहितत्वं प्रतीयते। जनस्य अभावः यत्र व्यञ्जनया बोध्यते। जनरहितत्वं निर्जनत्वं यदस्ति तस्य स्थानस्य तेन निर्जनत्वेन एव अत्र बलाकायां भयाभावः अस्ति। अतः आश्वस्तत्वरूपेण व्यङ्ग्यार्थेन जनरहितम् एतत् स्थानम् इति विद्यते। पर्यन्ते भवति अतः संकेतस्थानम् एतत्। एतदेव स्थानं संकेतस्थानम् अस्ति इति कयाचित् कञ्चित् प्रति बोध्यते। अतः व्यङ्ग्यार्थेन व्यङ्ग्यार्थस्य अत्र प्रतीतिः भवति। अतः आश्वस्तत्वरूप व्यङ्ग्यार्थस्य जनरहितत्वरूप व्यङ्ग्यार्थस्य च अत्र व्यञ्जकत्वं भवति। पर्यन्ते च अस्य स्थानस्य संकेतयोग्यता अपि व्यङ्ग्या भवति। इदं संकेतस्थानं वर्तते इति अर्थः अत्र विद्यते। इति कयाचित् कञ्चित् प्रति उच्यते। अत्र प्रतीयते यत् या नायिका यं नायकं व्यञ्जनया संकेतस्थानं बुबोधयिष्यति सा बलाकायाः पश्चाद्भागे वर्तते एवं नायकोऽपि पश्चाद्भागे वर्तते। अन्यथा यदि बलाका पश्येत् तदा सा उड्डीना भवेत्।
अतः बलाका स्थिति स्थानात् पश्चात् एतौ नायकौ स्थितौ स्तः इति व्यज्यते। अत्र मम्मटेन प्रसंगान्तरं विधाय व्याख्यायते। अथवा मिथ्या वदसि न त्वम् अत्र आगतो भूरिति। तर्हि प्रसंगान्तरं कल्पनीयं यत् नायिका पूर्वमेव सूचितवती यत् अत्र स्थाने त्वया आगन्तव्यं, किन्तु नायकः तत्र न गतः। नायिकां मिथ्या उक्तवान् यदत्र अहम् आगतः त्वं न आगता इति। तदा नायिका तत्र गत्वा दर्शयति, कथयति कि पूर्वमपि यथा बलाकाजा आसीत् सा भयरहिता आसीत्, इदानीमपि भयरहिता वर्तते। यदि त्वम् अत्र आगतः भवेः तदा सा बलाका उड्डीना स्यात्, निश्चेष्टा न स्यात्, निश्चला न स्यात्। अतः त्वं मिथ्या वदसि, त्वम् अत्र स्थाने न आगतवान्, न आगतः अभूः इति व्यज्यते। एवं प्रसंगान्तरम् अपि कृत्वा अस्य व्याख्यानं कृतं, किन्तु त्वम् अत्र न आगतः मिथ्या वदसि इति व्यङ्ग्यार्थोऽपि व्यङ्ग्यार्थेनैव जनरहितत्वेनैव ज्ञायते। जनरहितत्वरूपः एव वाच्यार्थः यत्र मिथ्या वदसि इत्यादि व्यङ्ग्यार्थं व्यनक्ति। और जनरहितत्वं तु आसक्तत्वेन व्यङ्ग्यार्थेन वेद्यः वर्तते। आश्वस्तत्वं निष्पन्दत्वेन वाच्येन व्यङ्ग्यम् अस्ति। इत्थं व्यङ्ग्यस्य व्यञ्जकत्वस्य व्यङ्ग्यार्थव्यञ्जकत्वस्य उदाहरणम् अत्र प्रदर्शितम्। अत्र पर्यन्ते नायिकायां संभोगाभासः अथवा विप्रलम्भाभासः व्यज्यते। यदि पूर्वं प्रकरणम् अस्ति कि एतत् संकेतस्थानम् अस्ति त्वया अत्र आगन्तव्यम् इति, तदा तत्र तु उपपत्तिं प्रति नायिकायाः अनुचिता रतिः द्योत्यते और तत्र संभोगः संभावितः अस्ति। अतः संभोग श्रृंगाररसाभासः। यदि तु प्रसंगान्तरं गृहीत्वा न त्वमत्र आगतो भूः इत्यादि व्यङ्ग्यार्थः स्वीक्रियते, तर्हि अत्र नायिकायां विप्रलम्भ श्रृंगार रसाभासः प्रतीयते। अर्थात नायिका विप्रलब्धा अस्ति, नायिकेन सा वंचिता इत्यादि विचारितम्। अत्र तु केवलम् एतदेव वक्तव्यम् अस्ति यत् अर्थोऽपि व्यञ्जकः भवति। शब्दस्तु व्यञ्जकः भवत्येव, एवं अर्थोऽपि व्यञ्जकः भवति। स वाच्यरूपः, लक्ष्यरूपः अथवा व्यङ्ग्यरूपः भवेत्। अर्थोऽपि व्यञ्जकः। एवं अर्थे केवलं प्रत्ययत्वम् एव ज्ञेयत्वम् एव न भवति, शब्दबोध्यत्वम् एव न भवति, अपितु अर्थान्तरबोधकत्वं व्यञ्जनया अर्थान्तरबोधकत्वं भवति। एवं अर्थेन अर्थान्तरस्य यदा बोधः मुख्यार्थबाधाद्यभावे भवति तदा तत्र अर्थे
व्यञ्जनाव्यापारः स्वीकरणीयः। इत्थं सर्वेषां प्रायशोऽर्थानां व्यञ्जकत्वमपीष्यते इति प्रतिपादितम्। पुनः अग्रे शब्दानां स्वरूपं प्रतिपादितम्। पूर्वं हि यथा विभागः कृतः कि शब्दः त्रिधा भवति, वाचकः, लक्षकः, व्यञ्जकश्चेति। तत्र वाचकशब्दः प्रथमं निर्दिष्टः अस्ति, यतः क्रमेण वाचकादीनां शब्दानां स्वरूपं वदति इति अवतरणवाक्यम् अग्रिमम् अस्ति। वाचकादीनां क्रमेण स्वरूपम् आह। कः आह? तो ग्रंथकृत। ग्रंथारंभे इत्यादि यत् वाक्यं प्रारंभे वर्तते, तत्र यत् ग्रंथकृत इति पदं वर्तते तदेव अत्रापि अनुवर्तते। अतः ग्रंथकारः वाचकादीनां स्वरूपं क्रमेण आह। तत्र वाचकः कः इत्यपेक्षायां तत्र आह साक्षात् संकेतितं योऽर्थम् अभिधत्ते स वाचकः। अत्र वस्तुतः व्यंजक शब्दः एव लक्षणीयः, किन्तु वाचक लक्षक शब्दः व्यंजक शब्दस्य आधारभूतः भवति। अतः वाचकस्वरूपं केवलं सूच्यते, वाचकस्वरूपं तु अन्यत्र शास्त्रेपि निरूपितम् अस्ति। तदेव अत्र मम्मटेन सूच्यते। सः शब्दः वाचकः भवति। कः? तो यः अभिधत्ते। अभिधत्ते इति क्रियापदम् अस्ति। अभि उपसर्गः धा धातुः। तो अभिधत्ते इत्यस्य अर्थः बोधयति इत्यर्थः करणीयः, न तु अभिधया बोधयति। अन्यथा आत्माश्रयः दोषः स्यात्। यतो हि वाचकः शब्दः अभिधया एव बोधयति, तो अभिधत्ते बोधयति, तो यह शब्दः अर्थं बोधयति, स वाचकः। यदि एतावदेव लक्षणं क्रियते कि यह शब्दः अर्थं बोधयति स वाचकः, तर्हि अस्य लक्षणस्य अतिप्रसंगः अतिव्याप्तिः लक्षके शब्दे व्यंजके शब्दे च भवति। यतो हि लक्षकः अपि व्यंजकः अपि च शब्दः अर्थं बोधयति एव। अतः अर्थस्य विशेषणम् अस्ति संकेतितं। यो अर्थः संकेतितः अस्ति। संकेतग्राहकानि यानि प्रमाणानि सन्ति, शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्याद् व्यवहारतश्च। वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धा इति व्याकरणादीनि संकेतग्राहकानि सन्ति कि अस्य शब्दस्य संकेतः संबंधः कस्मिन् अर्थे अस्ति इति व्याकरणादिना व्यवहारेण च पूर्वं ज्ञायते। तर्हि संकेतः संजातः यस्मिन् सोऽर्थः संकेतितः।
संकेत शब्दात् तारकत्कादित्वात् इतच प्रत्ययः अपि कर्तुं शक्यते कि संकेतः यस्मिन् संजातः अस्ति सः तं संकेतितं योऽर्थम् अभिधत्ते स वाचकः भवति। एवं संकेतितं संकेतितस्य अर्थस्य बोधकः शब्दः वाचकः इति तात्पर्यं भवति। अत्रापि पुनः लक्षक शब्दे अतिव्याप्ति भवति, यतो हि दृश्यते व्यवहारे वट इति पदस्य संकेतः अस्ति वृक्ष विशेषे। तो वट पदम वृक्ष रूपम वृक्ष विशेष रूपम संकेतितम अर्थम बोधयति। अतः वट पदम वट शब्दः वा वाचकः अस्ति। किन्तु क्वचन दृश्यते वट वृक्षस्य यत्र संयोगः वर्तते स ग्रामः अपि पश्चात् बट इति शब्देन निगद्यते। बटग्रामः बड़गांव इत्यादि। तर्हि इदानीं बटपदस्य संकेतः तत्र ग्राम विशेषेपि जातः। तर्हि बटपदं संकेतितं वृक्ष विशेषं रूपम अर्थम यदा बोधयति तदा स वाचकः इति वक्तव्यम्। अथवा ग्राम विशेषं बटनामकं यदि कश्चित् शब्दः बोधयति स वाचकः इति स्वीकरणीयम्। तर्हि उच्यते न साक्षात् पदम् अत्र दत्तं। संकेतः यत्र शब्दस्य साक्षात् भवेत्, तो वट शब्दस्य साक्षात् संकेतः वर्तते वृक्ष विशेषे। अतः वट शब्दः यदा वृक्ष विशेषं बोधयति तदैव स वाचकः इति वक्तुं शक्यते। किन्तु वट वृक्ष द्वारा वट शब्दः तत्र संकेतितः जातः, रूढ़ः जातः ग्राम विशेषे। तो ग्राम विशेष रूपः अर्थः वट शब्दस्य साक्षात् संकेतितः नास्ति। अतः परंपरया संकेतिते अर्थे यह शब्दः प्रयुज्यते तस्मिन् शब्दे वाचकत्वस्य अतिव्याप्तिं निवारयितुं साक्षात् इति विशेषणं दत्तम् अस्ति। अर्थात संकेतः साक्षात् भवेत्। तो साक्षात् संकेतितम् अर्थं यह अभिधत्ते स वाचकः शब्दः उच्यते। पुनः अपरे वदन्ति साक्षात् इति अभिधानक क्रियायाः विशेषणम् इति वक्तव्यम्। तर्हि यह शब्दः साक्षात् संकेतितम् अर्थं साक्षात् अभिधत्ते सवाचकः भवति इत्यर्थः स्वीकरणीयः। तत्र साक्षादिति अभिधानक क्रियायाः विशेषणत्वेन व्यंजक शब्दे अतिव्याप्तिः निवारणीया भवति। व्यंजक शब्दे किं भवति? नानार्थकाः ये शब्दाः भवन्ति, यथा सैन्धव शब्दः,
अश्वबोधकः अपि भवति एवं लवणविशेषस्यापि बोधकः वर्तते। तर्हि सैन्धवपदस्य साक्षात् संकेतः लवणविशेषेऽपि वर्तते एवं च अश्वेपि अश्वविशेषेपि सिन्धुदेशोद्भवे अश्वविशेषेपि संकेतः अस्ति। किन्तु यदा भोजनस्य प्रकरणं भवति तदा सैन्धवम् आनय इत्यत्र प्रकरणेन सैन्धव शब्दस्य अभिधा या वर्तते वाचकत्वं यदस्ति तत्र लवणविशेषे नियन्त्रितं भवति। सैन्धव शब्दस्य अश्वरूपार्थोपस्थापकत्वं तत्र प्रकरणेन प्रतिबध्यते। अतः तत्र सैन्धव पदम् अभिधया लवण विशेषं बोधयति। अतः सैन्धव पदं लवण विशेषे तत्र वाचकम् इति कथ्यते, तत्र वाचकत्वं स्वीक्रियते। किन्तु तत्रापि अश्वविशेष रूपस्य उपस्थितिः अनुभव सिद्धा वर्तते। तत्र अश्वरूपो रूपार्थोपस्थिति जनकत्वम् अपि तत्र सैन्धव पदे भवति भोजन प्रसंगे ज्ञाते सत्यपि। तर्हि तत्र सैन्धव पदेन अश्वरूपः यः अर्थः अस्ति स व्यञ्जनया बोध्यते इति मम्मटस्य ध्वनिकाराणां च मतम् एकं वर्तते एतत्। अतः एतादृशे भोजन प्रसंगे सैन्धव पदम् अश्वविशेष रूपम् अर्थं व्यञ्जनया बोधयति स वाचकः नास्ति। तो यद्यपि सैन्धव पदस्य साक्षात् एव संकेतः वर्तते लवण विशेषे अश्वविशेषे, एवं एतादृशे भोजन प्रसंगे सैन्धव पदम् अश्वविशेषं बोधयति। तत्र सैन्धव पदे व्यञ्जकत्वं स्वीक्रियते, व्यञ्जकः अस्ति तत्र सैन्धव पदम्। अतः यदि साक्षात् इति विशेषणम् अभिधानक्रियायाः न दीयते तर्हि नानार्थकस्थले व्यञ्जकशब्दे लक्षणस्य अतिप्रसंगः स्यात्, अतिव्याप्तिः स्यात्। एवं साक्षात् अभिधत्ते इति कथनेन तत्र सैन्धव पदं साक्षात् लवण विशेषं बोधयति, परंपरया तु तत्र अश्वविशेषं बोधयति। अतः व्यञ्जक शब्दे अतिव्याप्ति न भवति। एवं साक्षात् पदस्य समन्वयः संकेतितम् इति पदेनापि कृतम् एवं अभिधत्ते इति पदेनापि कृतम्। तर्हि जातः अर्थः यः शब्दः साक्षात् संकेतितम् अर्थं साक्षात् अभिधत्ते बोधयति स वाचकः इति।